व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य द्वितीयाह्निकस्य व्याख्यानं चलति। तत्रापि पूर्वदिने तावत् नानय पूर्वात् तत्पुरुषात् दचतुर संगत लवण भट युध कत रस लसेभ्यः इति सूत्रस्य व्याख्यानं चलति। एतस्य सूत्रस्य अनन्तरं पृथ्वादिभ्यः विनिज्वा गुणवचन ब्राह्मणादिभ्यः कर्मणि च स्तेनाद्यत्नलोपश्च हायनान्त इवादिभ्यो अण् एतेषां समेषां सूत्राणां व्याख्यानम् अद्य भवति। पूर्वदिने विचारितः आसीत् यत् एवं तर्हि ज्ञाप्यति आचार्यः उत्तरः भावप्रत्ययः सापेक्षात् भवति। उत्तरः भावप्रत्ययः सापेक्षात् भवति। किमेतस्य ज्ञापने प्रयोजनम् इति यत् प्रश्नम् आसीत् तस्य विषये उत्तरं दत्तमासीत् यत् नय समासाद् अन्यः भाववचनः स्वरोत्तरपदवृद्ध्यर्थं भवति। स्वरार्थम् उत्तरपदवृद्ध्यर्थं च एतद्वार्तिकम् अत्र तस्य भावस्तोत्र इति सूत्रे समागतं यत्र स्वरार्थस्य उदाहरणं तत्र अप्रदिमा मृदिमा इति प्रयोगः दत्तः। तत्र पृथुशब्दात् मृदुशब्दात् इमनिच प्रत्ययः भवति। अत्र इवरिच प्रत्ययस्य सत्वात् चितः इत्यनेन अत्र अन्तोदात् तत्र चितः इत्यनेन स्वरितः भवति एवं रूपेण अत्र तो स्वरार्थम् एतस्य प्रयोजनं वर्तते। एवं उत्तरप्रतिविध अशौक्ल्यम् आकाशनम् इत्यत्र उत्तरपदवृद्ध्यर्थम् अत्र आवश्यकता भवति तत्र उत्तरपदस्य तत्र कार्ये सति। तो एवं रूपेण अत्र उभयोः विचारः अत्र सञ्जातः। अत्र एतस्य विषये एव अत्रापि उच्यते। अत्रापि नय समासाद् अन्यः भाववचनः स्वर उत्तरपद वृद्ध्यर्थम् इत्युक्तं वर्तते। अत्र विषये अग्रेपि कश्चन विचारः भवति। तद्विषये वयम् अत्र विचारयामः। क्षणं तत्र पालयन्तु।
अत्र यथा पूर्वम् अस्माभिः कथितम् आसीत् यत् अत्र स्वरस्य विधानं यद् भवति, यथा पूर्वम् उक्तम् आसीत्, तत्र सूत्रं चितः इति सूत्रं वर्तते। तेन चितः इति सूत्रेण अन्तोदात्तता भवति, क्षम्यतां तत्र स्वरितः न भवति, अन्तोदात्तता भवति, कदाचित् विस्मृतं भवति। तो चितः इति सूत्रेण अन्तोदात्तता भवति। अथ च उत्तरपदवृद्धिः या भवति सा तत्र नयः शुचीश्वर क्षेत्रज्ञ कुशल निपुणानाम् इति सूत्रेण अत्र उत्तरपदवृत्तिः भवति, नयः परस्य एतेषां तत्र शब्दानाम्। एवं उत्तरपदवृद्धि विषये तत्र सूत्रं वर्तते, नयः शुचीश्वर क्षेत्रज्ञ कुशल निपुणानाम् इति सूत्रम्। अथ च इमनिच् इत्यत्र चितः इति सूत्रेण अत्र अन्तोदात्तार्थम् अत्र स्वरार्थम् इत्युक्तं वर्तते। एवं अत्र अयं विचारः समागतः। अग्रे तावत् कथनीयमस्ति। भाष्यकारः एतद्विषये अग्रे कथयति, एतदपि नास्ति प्रयोजनम् आचार्यप्रवृत्तिर्ज्ञाप्यति सर्व एते तद्धिताः सापेक्षात् भवन्ति यदयं नयो गुणप्रतिषेधे सम्पाद्यरः हितालमर्थाः तद्धिताः इत्याह। अत्र यत् प्रयोजनम् अत्र दत्तम् आसीत्, यदि उत्तरः भावप्रत्ययः सापेक्षात् भवति तत्र एतदपि उत्तरं शोभनं नास्ति। कथमिति एतद्विषये भाष्यकारः कथयति, आचार्यप्रवृत्तिर्ज्ञापयति सर्वे एते तद्धित प्रत्ययाः सापेक्षात् भवन्ति। न केवलं त्वतलादयः भावप्रत्ययाः एव सापेक्षात् भवन्ति, अपि तु सर्वे तद्धित प्रत्ययाः सापेक्षात् भवन्ति। अत्र एतत् सूत्रं यद् वर्तते, नयो गुणप्रतिषेधे सम्पाद्यरः हितालमर्थाः तद्धिताः इत्येवं विषये अत्र चिन्तनम् अस्ति। अत्र एतत् सूत्रं कथयति यत् यत् अत्र सूत्र एतत् कथयति सम्पाद्यर्थ तद्धितान्तात्
नयः गुणप्रतिषेधे वर्तमानात् परे अन्तोदात्ताः भवन्ति इति एतस्य कथनं वर्तते सूत्रस्य। अर्थात एतत् सूत्रं तत्र संपादने अर्थे एवं अर्ह अर्थे हितार्थे अलमर्थे ये तद्धिताः भवन्ति ते नयः गुणप्रतिषेधे वर्तमानात् परे अन्तोदात्ता भवन्ति इति सूत्रस्य कथनं वर्तते। अनेन ज्ञायते यदा नयः अत्र गुणप्रतिषेधे वर्तमानाः एते भवन्ति तर्हि सापेक्षाः भवन्त्येव इति कृत्वा सापेक्षात् भवन्ति इति यदम् इत्यरूपेण अत्र भाष्यकारः आह। अत्र कैयटनागेशयोः भूयान् विचारः वर्तते, स विचारः अस्माभिः अत्र उच्यते। यदयम् इति प्रतीकमादाय तत्र कैयटः कथयति वत्सेभ्यो नहितः इत्यादौ प्रतिषेधात् तद्धितानुत्पत्तौ नयः परस्य सम्पाद्यर्थ तद्धितान्तस्य अन्तोदात्त विधानम् अनुपपन्नम् तत्क्रियमाणं सामान्येन सर्वः तद्धितः नैर्थापेक्षात् भवति इति ज्ञापयति। तदेव सूत्रमेतत् प्रत्याख्यातम्। त्वतलभ्यां नय समासः इत्येतद् इदानीं विध्यर्थं न नियमार्थम्। चतुरादिभ्यस्तु नय अपेक्षेभ्यः अनभिधानात् श्यय न भवति। कृते तु नय समासे ब्राह्मणादेः आकृतिगणत्वात् श्यय सति चतुर्यम् इति भवति। एवं यथा तथ यथा पूर्व इत्यादिभ्यः अपि पर्यायेण इत्येतत् सूत्रं विवक्षा भेदेन रूपद्वयं सिद्धिं मत्वा भाष्यकारेण अत्र प्रत्याख्यायते। यदा पूर्वं भाव विवक्षा पश्चात् प्रतिषेध विवक्षा भवति तदा अयाथा तथ्यम् अयाथा पूर्यम् इत्यादि प्रयोगाः भवन्ति। पूर्वं तु प्रतिषेध विवक्षायाम् आयथा तथ्यम् आयथा पूर्यम् इति भवति, किन्तु प्रतिषेध विवक्षा पूर्व प्रतिषेध विवक्षा पश्चात् प्रतिषेध विवक्षा यदा भवति तदा अयाथा तथ्यम् अयाथा पूर्यम् इति प्रयोगाः भवन्ति इति कैयटः प्रतिपादयति। न पत्युर्भावः इत्यत्र पतिशब्दः केवलं प्रातिपदिकं न पत्यन्तम् इति यगभावे त्वतलभ्यां नय समासः इति वचनात् नय समासे कृते त्वतलौ भवतः। तेन न पटोर्भावः न मनुष्यस्य भावः न द्विहायनस्य भावः इत्यादौ पूर्वोक्त ज्ञापकात् नयर्थापेक्षत्वेपि पूर्वं प्रत्ययः पश्चात् नय समासः भवति। तेन अपाटवम् अमनुष्यकम् अद्वैहायनम् इत्यादि प्रयोगाः भवन्ति। अशुचि शब्दात् तु तत्पुरुषात् इगन्तात् इति इष्यते एव अण। तेन आशौचम् अशौचम् इति प्रयोगद्वयं भवति। एवं अग्रे तत्र नयः शुचीश्वरी इति पूर्वपदस्य वा वृद्धिः उत्तरपदस्य नित्यं पूर्वपदस्य वा उत्तरपदस्य नित्यं वृद्धिः भवति। तेन न शुक्लस्य भावः इत्यादौ सापेक्षात् क्षय उत्पत्तौ अशौक्ल्यम् इत्यादि भवति। तदेव सूत्रेऽस्मिन् प्रत्याख्याते लक्ष्यदर्शनवशात् क्वचित् भाव निषेध युगपद्विवक्षायां ज्ञापकात् नयर्थापेक्षत्वे पूर्वं यथा प्राप्तं भाव प्रत्ययः पश्चात् नय समासः त्वतलौ तु कृते नय समासे क्वचित् पूर्वं भाव विवक्षत क्वचित् पूर्वं निषेध विवक्षत। तो यदा पूर्वं निषेध विवक्षा भवति तदा पूर्वं नय समासः अनन्तरं भाव प्रत्ययः। यदा पूर्वं भाव विवक्षा भवति तर्हि पूर्वं तत्र त्वतलादि प्रत्ययाः अनन्तरं तत्र
नय समासः इति एतस्य तात्पर्यमत्र बोध्यम्। एतस्मिन् विषये अत्र नागेशः अपि स्वीयं विचारं प्रस्तौति। सः कथति यत्र नयम् अनपेक्ष तद्धितं कृत्वा न तत्पुरुषे उत्तरपदार्थसदृशः अन्यः प्रतीयते न तु हितत्वादि गुण प्रतिषेधः इति न सूत्रोदाहरण संभवः। यद्यार्थी तत्प्रतीतिः अस्ति इत्युच्यते तदा ज्ञापकत्व असंभव, तदा ज्ञापकत्व न भवति। पूर्वं नय समासे तु तद्धितान्तोत्तर पदाभावः इति हितार्थे नय प्रकृत्यर्थयोः युगपद अन्वयं विवक्षित्वा पूर्वं तद्धितं कृत्वा पश्चात् अवयवद्वारक सामर्थ्याश्रयेण तद्धितान्तेन नय समासे उदाहरणं वाच्यम्। तत्र च हितार्थस्य सापेक्षत्वात् वृत्त्यप्राप्तौ अत्र ज्ञापकत्वम् अर्थात् तत्र सापेक्षत्वेपि यत्र वृत्तिर्भवति इत्यर्थः। वत्सार्थे उभय विवक्षा इति तु न युक्तम् गुणप्रतिषेधस्य अप्रतीतेः। उभय विवक्षा सति गुण अर्थात् भाव विवक्षा प्रतिषेध विवक्षा उभय विवक्षा तत्र न भवितुमर्हति। यदा इत्थम् अत्र उक्तं वर्तते नागेश तत्र कैयटेन इदं तु न युक्तम् इत्युक्तं वर्तते। तत्र एतद् विषये अत्र कथयति नागेशभट्टः एवं हि प्रत्ययार्थस्य सापेक्षत्वं न प्रकृत्यर्थस्य यदि सापेक्षात् भवन्ति ज्ञाप्यार्थाः संगति। अर्थात् प्रत्यार्थस्य सापेक्षत्वं भवति न प्रकृत्यर्थस्य इति सापेक्षात् भवन्ति इति ज्ञाप्यार्थाः संगतिः इति एतस्य तत्र इदं तु न युक्तम् इति कथनस्य आशयः। अग्रे तावत् अत्र कैयट नागेशः कथयति किंच हितार्थस्य प्रधानस्य किंच हितार्थस्य प्रधानस्य प्रतिषेध सापेक्षत्वेपि अप्रधानस्य वस्यस्य न सापेक्षता इति कुतः तद्धितानुत्पत्तिः इति भवति च प्रधान सापेक्षस्य समासः इत्यस्य उपमितम् इति सूत्र न्याय सिद्धतायाः कैयटे उक्तत्वेन वृत्त्यन्तरेऽपि प्राप्तेः नय अप्राप्तौ मानाभावात् अर्थात् नय अप्राप्तौ अत्र किञ्चित् प्रमाणं नास्ति। अतेऽपि पिठिषति भोक्तुम् इत्यादौ अत्र सन सिद्धिर्भवति। भोक्तुम् इत्यस्य पठन कर्मक इच्छायाम् अन्वयात् गुणप्रतिषेध ग्रहणम् अत्र ज्ञापकम् इति तु वक्तुं युक्तम्। तस्य हि अगार्धवरथिकः इति प्रत्युदाहरणं तस्य भवति। तत्र हि गर्धवरथारोहण कर्तृभिन्नः इत्यर्थे आर्थिक गुण प्रतिषेध सत्वात् प्रत्युदाहरणत्वात् संगतिरेव अन्यथा अवत्सीयः इत्यत्रापि हिताद्यर्थे नयर्थवत्स योर युगपद अन्वय विवक्षायामपि हितस्य धर्मित्वेन तत्र नयर्थात्यन्ताभावान्वये हिताभावः प्रतीयते न गुण प्रतिषेधः। भेदार्थकत्वे तु न वाच्यवृत्त्या अपितु आर्थी एव इति तस्यापि उदाहरणत्वं न स्यात्। वत्सहितत्वाभावान् इत्यर्थस्तु न वक्तुं शक्यते। प्रवृत्तिनिमित्तस्य अन्यत्र विशेषणतायाः तदाश्रयस्य अन्यत्र विशेषतायाश्च अदृष्टचरत्वात् अत्यन्तम् अव्युत्पन्नत्वाच्च अर्थात् तादृशः प्रयोग क्वचिदपि एवं भूतः न दृश्यते। सूत्रं तु गुणप्रतिषेधगम्ये इत्येवं सुयोज्यं न तु तद्बलात् ईदृश व्युत्पत्त्यन्तरकल्पना अवकाशः अर्थात् एवं भूता कल्पना न करणीया। तस्मात् गर्धवरथे युगपद उभय विवक्षायां परत्वात् तद्धितोत्तरं समासे प्रत्युदाहरणत्वम् एतस्य वक्तुं शक्यते। यदा हि गर्धव रथ भिन्नार्हणकर्ता इत्यर्थः क्वचित् तत्र वर्तते तदा गुणप्रतिषेधः न भवति गुणप्रतिषेधाभावः। तत्र च परत्वात् पूर्वं तद्धिते कृते अवयवद्वारक सामर्थ्याम् आश्रित्य
तद्धितान्तेनैव अत्र समासः भवति न तु तद् अवयवत्वेन अस्मादेव प्रतिषेधात् ज्ञापकात् अन्यथा तद्धितान्तस्य उत्तरपदत्वाभावात् विद्या प्राप्तौ निषेधवैयर्थं स्पष्टमेव इति दिक् एवं रूपेण अत्र नागेशभट्टोऽपि एतस्मिन् विषये व्याख्यातवान्। तो एवं एतस्य सूत्रस्य विषये विचारः अत्र सञ्जातः। अनेन विचारेण किम् आयातम् इत्यपि तत्र ध्येयं वर्तते। वस्तुतः भाष्यकारस्य एतदेव अत्र प्रतिपाद्यं वर्तते यत् एवं नास्ति यत् तद्धिताः सापेक्षात् न भवन्ति अपि तु सर्वे एते तद्धिताः सापेक्षादपि भवन्ति यतोहि यथा यथा सापेक्षम् असमर्थवद् भवति इति असामर्थ्यात् तत्र वृत्तिर्न स्यात् इति विषये अत्र भाष्यकारः कथयति यत् सर्वे एते तद्धिताः सापेक्षात् भवन्ति नयः गुणप्रतिषेधे सम्पाद्यर्ह हितालमर्थाः तद्धिताः इति विषये तत्र उदात्तविधानसामर्थ्यात् तथा दृश्यते। एवं एतस्य विषये विचारः अत्र जातः। तस्यैव अत्र विस्तरेण विवेचनं कैयटेन नागेशेनापि तत्र विहितम्। अग्रे तावत् सूत्रं वर्तते पृथ्वादिभ्यः इमनिज्वा इति सूत्रमस्ति। एतस्य सूत्रस्य किं तात्पर्यम् इति विषये अत्र काशिकाकारः वदति यत् पृथु इत्येवमादिभ्यः प्रातिपदिकेभ्यः इमरिच प्रत्ययः विकल्पेन भवति तस्य भावः इत्येतस्मिन् अर्थे। अर्थात् पृथ्वादिगण पठितेभ्यः षष्ठ्यन्तेभ्यः प्रातिपदिक संज्ञकेभ्यः सुबन्तेभ्यः इमनिच प्रत्ययः विकल्पेन भवति इति मुख्यम् एतस्य तात्पर्यमायाति सूत्रस्य। अत्र वा इति कथनम् अर्थात् विकल्प विधानं तत्र अणत्वतलादि प्रत्ययानां समावेशार्थं वर्तते। वावचनम् अणादेश समावेशार्थं। तेन प्रथोर्भावः प्रतिमा पार्थवं मृदिमा मार्दवम् इत्येवं सिद्ध्यति। अत्र इमनिच इत्यत्र तुरिष्ठे मेयस् सुः इति सूत्रेण अत्र टी अत्र पृथु इत्यत्र उकारः यः टी वर्तते तस्य लोपः भवति। ररितो हलादेर् लघो इति रेफादेशः जायते। अत्र पृथु इत्यत्र प्रिघटकस्य ऋकारस्य स्थाने तेन प्र इति भवति। एवं मृदु इत्यत्र मृघटकस्य ऋकारस्थाने अपि रेफः भवति ररितो हलादेर् लघो इति सूत्रेण। त्वतलौ सर्वत्र भवतः एव त्वतलौ सर्वत्र भवतः यः कश्चन अपि प्रत्ययः स्यात् तत्रापि त्वतलौ इति प्रत्ययौ भवतः एव। तेन पृथोर्भावः पृथुत्वं पृथुता मृदुत्वं मृदुता इत्येवं प्रयोगाः भवन्ति। अत्र जिज्ञासा भवति पृथ्वादिगणे कति शब्दाः वर्तन्ते केचते शब्दाः इति जिज्ञासायाम् अत्र काशिकाकारः वदति पृथु मृदु महत् पटु तनु लघु बहु साधु वेणु आसु बहुल गुरु दंड उरु ऊरु खंड चंड बाल अकिंचन होढ़ पाक वत्स मंद स्वादु ह्रस्व दीर्घ प्रिय वृष ऋजु क्षिप्र क्षुप्र क्षुद्र एते शब्दाः पृथ्वादिगणे पठिताः सन्ति। अयं पृथ्वादिगणः आकृतिगणः नास्ति। अतः ये शब्दाः पठिताः तेभ्यः एव भावे अर्थे इमनिज भवति। तत्र अन्ये च भावप्रत्ययः यथा सम्प्राप्ताः भवन्ति। एवं रूपेण एतस्य विचारः अत्र काशिकाकारेण विहितः। भाष्यकारः अत्र किं व्याख्याति एतस्मिन् सूत्रे तव विचारयामः। भाष्यकारः कथयति वा वचनं किमर्थम् एवं वा वचन विषये अत्र प्रश्नः। तत्र वा वचनस्य प्रायः तत्र भवति यतो हि वृत्तिर्भवति वृत्तेरभावः भवति वृत्तेरभावः कः विग्रहवाक्यम्।
तो अनेन ज्ञायते वा इति वचनात् एक तत्र भावपक्षे तावत् हिमनिच प्रत्ययः भवति, अभावपक्षे वाक्यं भवति। पृथ्वीर्भावः इति विग्रहवाक्यम्। एवं प्रतिमा इति तत्र प्रत्ययान्तभागः वर्तते। अतः अत्र वावचनं वाक्यमपि यथा स्यात् पक्षे एतदर्थमत्र वर्तते। भाष्यकारः कथयति नैतदस्ति प्रयोजनं, एतत् प्रयोजनं भवितुमर्हति। कथमिति चेत् अत्र या विभाषा सा सामान्या विभाषा नास्ति, अपितु प्रकृता महाविभाषा तया वाक्यमपि भविष्यति। अत्र प्रकृता महाविभाषा इति का वर्तते, का सा प्रकृता महाविभाषा येन वाक्यमपि भवति। तत्र एतद्विषये अत्र विचारणीयमस्ति। यत् भाष्यकारः एतस्मिन् विषये किं संकेतयति, कः संकेतः वर्तते भाष्यकारस्य। तत्र भाष्यकारस्य महाविभाषा यः संकेतः अत्र वर्तते, तत्र भाष्यकारः समर्थानां प्रथमाद् वा इति सूत्रं स्मारयति। समर्थानां प्रथमाद् वा इति वा इति महाविभाषा वर्तते। तेन एकदा तत्र भावपक्षः, एकदा तत्र विग्रहपक्षः, विग्रह नाम तत्र विद्याभावपक्षः। अतः तेनैव अत्र वाक्यावस्था सिद्धा भवति। पुनरपि अत्र वावचनं किमर्थं प्रकृता महाविभाषा तया वाक्यमपि भविष्यति तर्हि प्रयोजनं त्वतलौ अपि यथा स्यात्। अत्र वावचनस्य प्रयोजनम् एतदेव वर्तते यत् पूर्वप्रसक्तस्य कार्यस्य अत्राय प्रसक्तिः स्यात्। पूर्वप्रसक्तं कार्यं किं? त्वतलविधानरूपं कार्यं वर्तते। तच्च कार्यम् अत्र पृथ्वादिगणपठितेभ्यः अपि स्यात्। एतदर्थम् अत्र वावचनम् इति वर्तते। त्वतलौ अपि यथा स्यात् उच्यते। एतदपि नास्ति प्रयोजनं। कथमिति चेत् आचत्वात् इत्येतस्माद् यत्नात् त्वतलौ भविष्यतः। यतोहि आचत्वात् इति ब्राह्मणस्त्वः इति सूत्रपर्यन्तं तत्र त्वतलौ भवतः इति आचत्वात् इति सूत्रेण प्रमाणितम्। अतः तेनैव तत्र त्वतलौ इति प्रत्ययौ अपि भवत एव। पुनः वावचनम् इति किमर्थम्? अतः उत्तरं पठति पृथ्वादिभ्यो वावचनम् अणसमावेशात्। यत् त्वतलौ इति प्रत्ययोः त्वतल प्रत्यययोः समावेशः आचत्वात् इति सूत्रेण तु भवितुमर्हति, किन्तु अणप्रत्ययस्य कथमपि न भवितुमर्हति। यतोहि अणप्रत्ययस्य यद् विधानम् अत्र भवति भावे अर्थे, तस्य समावेशः कथं भवितुमर्हति। तत्र कार्यम् इत्थं वर्तते यत् अत्र तस्य भावस्तोतलौ एतस्य अनन्तरं अत्र हायनन्त युवादिभ्यो अण इगन्ताच लघुपूर्वात् इति सूत्रद्वयम् अण प्रत्ययं विदधाति। तर्हि अण इगन्ताच लघुपूर्वात् इत्यस्य सूत्रस्य प्राप्तिः अत्र भवति पृथ्वी इत्यत्र। पृथ्वी इति शब्दः इगन्तः लघुपूर्वश्च वर्तते इति कृत्वा तेन अण प्रत्ययस्य ग्रहणम् अत्र भवितुमर्हेत्। यदा पृथ्वादिभ्यो इमनिज वा इत्यत्र वाग्रहणं क्रियते, अन्यथा न भवितुमर्हेत्। अत्र इगन्ताच्च लघुपूर्वात् सूत्रेण विहितस्य अण प्रत्ययस्यापि समावेशः स्यात्। एतदर्थमत्र वावचनम् इत्युक्तं वर्तते इति भाष्यस्य प्रतिपादनमस्ति। पृथ्वादिभ्यो वावचनम् अणसमावेशार्थं पृथ्वादिभ्यो वाचनं क्रियते। अणसमावेशो यथा स्यात्
पार्थवम प्रतिमा एवं रूपेण। इत्थम अत्र अयं विचारः भगवता भाष्यकारेण अत्र सिद्धान्तितः। अग्रे तावत् सूत्रं वर्तते गुणवचन ब्राह्मणादिभ्यः कर्मणि च। तो गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रविषये कीदृशः विचारः भवति काशिकाकारस्य तावत् वयं पश्यामः। गुणवचन ब्राह्मणादिभ्यः इति यत् सूत्रं वर्तते तस्य व्याख्यानं विदधन् काशिकाकारः कथयति गुणम् उक्तवन्तः गुणवचनाः, अर्थात् गुणाः उच्यन्ते कथ्यन्ते यैः ते गुणवचनाः। गुणानां कथनं यैः शब्दैः भवति गुणवचनेभ्यः एवं भूतः शब्देभ्यः, अर्थात् ये गुणवाचिनः शब्दाः सन्ति तेभ्यः शुक्लनीलप्रभृतिभ्यः एवं ब्राह्मणादिभ्यश्च ब्राह्मणादिगणपठितेभ्यः शब्देभ्यः तस्येति षष्ठी समर्थेभ्यः, अर्थात् षष्ठ्यन्तेभ्यः। कस्मिन् अर्थे? कर्मण्यभिधेये, कर्मणि अर्थे, चकारात् भावे च अर्थे, अर्थात् कर्मणि भावे च शय प्रत्ययः भवति। अत्र कर्म शब्दः क्रियावचनः। कर्मणि अत्र कर्म नाम क्रिया, क्रियते इति क्रिया, क्रियते या सा क्रिया, क्रियते यत् तत् कर्म, अत्र कर्मणि प्रत्ययः। तेन क्रिया शब्दः क्षम्यतां, तत्र क्रियते या सा, एवं क्रियते या सा क्रिया। तो अत्र क्रिया, अत्र क्रियावाचकः शब्दः अत्र कर्म शब्दः, कर्मणि अर्थात् क्रियायां। तो जडस्य भावः कर्म वा जाड्यम्, अत्र जड शब्दः गुणवाचकः वर्तते, अतः अत्र शय प्रत्ययः। एवं ब्रह्मणादिभ्यः अपि खल्वपि ब्राह्मणस्य भावः कर्म वा ब्राह्मण्यम्, मानवस्य कर्म वा कर्म भावो वा मानव्यम्, एवं एतस्य स्वरूपं वर्तते। तो अत्र एतस्य भाव कर्म भावस्य कर्म कर्मणश्च अधिकारः तत्र कस्मिन् सूत्रे वर्तते या अथवा किं सूत्रं यावद् वर्तते तदा तद्विषये अत्र काशिकाकारः कथयति आपाद परिसमाप्तेः भावकर्माधिकारः, अर्थात् यदयं पादः पंचमाध्यायस्य प्रथमपादः वर्तते तस्य अंतिमं सूत्रं यावत् एतस्य भावार्थस्य तत्र कर्मार्थस्य च अधिकारः वर्तते। तो ब्राह्मणादि यत्र आकृतिगणाः सन्ति, आदिशब्दः अत्र ब्रह्मणादि इत्यत्र आदिशब्दः प्रकारवचनः सदृशवाचकः इत्यर्थः। तो चातुर्वर्ण्यादीनां स्वार्थ उपसंख्यानम चातुर्वर्ण्यादीनां अत्र स्वार्थे तत्र शय प्रत्ययः भवति। चत्वारे एव वर्णाः चातुर्वर्ण्यं, चत्वारः एव आश्रमाः इति चातुराश्रम्यं, त्रयः एव लोकाः इति त्रैलोक्यं, त्रयः एव त्रीणि एव ऐश्वर्याणि इति त्रैश्वर्यं, षडेव गुणाः इति षाड्गुण्यम्, एवं सेना इति सैन्यं, सन्निधि इति सान्निध्यं, समीप इति सामीप्यम्, उपमा इति औपम्यं, सुखम् इति सौख्यम्। अत्र सर्वत्र चतुर्वर्ण्यादि शब्दानाम् एतेषां पूर्वकथितानाम् अत्र स्वार्थे तत्र शय प्रत्ययः भवति। सुखमेव सौख्यम्, उपमा एव औपम्यं, समीपमेव सामीप्यं, सन्निधिरेव सान्निध्यम् एव रूपेण ज्ञातव्यं वर्तते। अत्र ब्राह्मणादिगणे ब्राह्मण बाडव माणव चोर मूक आराधय विराधय अपराधय उपराधय एकभाव द्विभाव त्रिभाव अन्यभाव समस्थ विषमस्थ परमस्थ मध्यस्थ अनीश्वर एवं कुशल कपि चपल
अक्षेत्रज्ञ निपुण अर्हतो नुम च आर्हन्त्यम संवादिन संवेशिन बहुभाषिन बालिश दुष्पुरुष कापुरुष दायाद विशेषि धूर्त राजन संभाषिन शीर्षपातिन अधिपति अलस पिशाच पिशुन विशाल गणपति धनपति नरपति गुडुल नीव विधान विष एते अत्र सर्वे शब्दाः अत्र एतस्मिन् ब्राह्मणादिगणे पठिताः। एवमेव तत्र कानिचित् गणसूत्राणि अपि सन्ति। यथा सर्ववेदादिभ्यः स्वार्थे चतुर्वेदस्य उपधवृद्धिः चातुर्वैद्यम् एवं तत्र ब्राह्मणादिगणे एतेषां पाठः वर्तते। अस्तु तावत् भाष्यदृष्ट्या विचारः क्रियते। ब्राह्मणादिषु चातुर्वर्ण्यादीनाम् उपसंख्यानम् इति वार्तिकं यस्य चर्चा पूर्वं कृता आसीत्। ब्राह्मणादिषु चातुर्वर्ण्यादीनाम् उपसंख्यानं कर्ता अर्थात् तेषां ग्रहणं करणीयं। तत्र स्वार्थे तेषाम् उपसंख्यानं भवति। चतुर्वर्णानां भावः चातुर्वर्ण्यं चतुर्वेदानां भावः चातुर्वैद्यं चतुर्णाम् आश्रमाणां भावः चातुराश्रम्यम् इति तत्र भवति। चातुर्वर्ण्यादीनाम् इति विषये कैयटः वदति प्रत्ययान्तोच्चारणं भावकर्म संबंध निवृत्त्यर्थम्। चातुर्वर्ण्यादीनाम् अत्र प्रत्ययान्तस्य उच्चारणं किमर्थं कृतं वर्तते? तत्रोच्यते प्रत्ययान्तोच्चारणं भावकर्म संबंध निवृत्त्यर्थम्। अर्थात् अत्र चतुर्णां वर्णानां भावः कर्म वा इति तत्र अर्थः नास्ति, अपितु चतुर्वर्णाः इति चातुर्वर्ण्यं चतुराश्रमाः इति चातुराश्रम्यम् एवमेव चत्वारो वेदाः इति चातुर्वैद्यम् एव रूपेण अत्र विचारः भवति। अत्र स्वार्थे शय प्रत्ययः भवति। अतएव अत्र कथयति स्वार्थे एव शय भवति। चत्वारो वर्णाः चातुर्वर्ण्यं चतुर्वेदमेव चातुर्वैद्यम् अथवा चतस्राः विद्या अधीते। अत्र विद्या लक्षणकल्पसूत्रान्तादकल्पादेः इति अत्र ठक प्रत्ययः अपि प्राप्तः भवति। सर्वसादरे द्विगोश्चल इति लुक् भवति तस्य। चतुर्विद्या एव चातुर्वैद्यम् अनुशतिकादेः आकृतिगणत्वात् तत्र उभयपदवृद्धिर्भवति अनुशतिकादीनां च इति सूत्रेण। अग्रे तावत् तत्र वार्तिकं भवति अर्हतो नुम् च यस्य विषये पूर्वमपि चिन्तनं जातम्। अर्हतो नुम् च इति अत्र गणसूत्रं वर्तते। अर्हतो नुम् च वक्तव्य अर्थात् अर्हत शब्दात् अत्र शय प्रत्ययः अपि भवति नुमागमोऽपि भवति। तेन अर्हतो भावः आर्हन्त्यम् आर्हन्ति आर्हन्त्यं भवति पुल्लिङ्गे पुनः क्षम्यतां तत्र नपुंसकादिषु आर्हन्ति भवति स्त्रीविवक्षायां। षित्करणात् अत्र शय इत्यत्र षित्करणात् अत्र ङीष् प्रत्ययः भवति। तो षित्करणात् स्त्रियाम् अपि शयन्तः प्रयोगः तथा च औचति मैत्री इत्यादीनां प्रयोगः दृश्यते इत्येवं कैयटः अत्र व्याख्यातवान्। अग्रे सूत्रं वर्तते स्तेनादियत्नलोपश्च इति एतत् सूत्रं वर्तते। अत्रापि काशिकाकारः वदति यत् स्तेनाद्यन्नलोपश्च स्तेन शब्दात् षष्ठी समर्थात् भावकर्मणोः यत् प्रत्ययो भवति न शब्दस्य च लोपः भवति। तस्तेनस्य भावः स्तेयम्। तत्र स्तेनस्य भावः इति विग्रहे स्तेन शब्दात् तत्र यत् प्रत्ययः स्तेन घटकस्य नकारस्य च लोपः तेन स्तेय इति स्वादिकार्ये सति स्तेयम् इति निजायते। स्तेनात् इति केचित् यो विभागं कुर्वन्ति। स्तेनात् इति केचित् यो विभागं तेन स्तेनात् स्यय भवति तेन स्तैन्यम् इत्यपि जायते। एवं ततश्च यन्नलोपश्च तेन स्तेनादित्येव स्तेयम् इत्यपि भवति। तेन रूपद्वयस्य सिद्धिः जायते अनया रीत्या इति व्याख्यातवान् अत्र काशिकाकारः स्तेनान्नलोपस्य इति सूत्रम्।
अत्र भाष्यकारः अत्र चिन्तयति किमिदं न लोपे वर्णग्रहणं न लोपे वर्णग्रहणं किमर्थं वर्तते क्षम्यताम् अत्र किमिदं न लोपे वर्णग्रहणम् आहोषित संघातग्रहणं वर्णग्रहण इत्युक्ते केवलं न इत्यस्यैव लोपः तद्घटकस्य अकारस्य च न लोपः इति तात्पर्यं वर्तते संघात इत्ये अकार विशिष्टस्य नकारस्य लोपः इति प्रश्नः किमिदं न लोपे वर्णग्रहणम् आहोषित संघातग्रहणम् अर्थात तत्र न घटकस्य केवलं नकारस्य लोपः भवति आयुष्यति अकार विशिष्टस्य नकारस्य लोपः भवति अत्र किं तात्पर्यं वर्तते न लोपस्य इत्यस्य तद्विषये भवति किञ्चातः वर्णग्रहणं वा स्यात् संघातग्रहणं वा स्यात् उच्यते वर्णग्रहणं चेदुच्यते स्तेयं न लोपे कृते अयादेशः प्राप्नोति न लोपे कृते स्तेयम् इत्यत्र किं स्यात् अया नकारस्य लोपः भवति चेत् केवलं वर्णग्रहणस्य तथा अकारः अवशिष्टः स्यात् तेन स्थे घटकस्य एकारस्य यचोयवयसूत्रेण अयादेशे सति तत्र स्थयम् इति रूपं स्यात् स्थेयं न स्यात् स्थैर्यम् इति रूपं स्यात् अधसंघातग्रहणम् अन्तस्य लोपः कस्मात् न भवति यदा संघातग्रहणं यदा अन्तस्य लोपः कस्मात् न भवति तो सिद्धः अन्त्यलोपः यस्य इत्येव यस्य इत्यकार लोपः अत्र भवति तेन अत्र कार्यं जायते यस्य इत्युक्ते अत्र यस्येति च यस्य इत्यनेन यस्येति च इति सूत्रेण अत्र लकारस्य लोपः भवति तत्र आरम्भसामर्थ्यात् सर्वस्यैव भविष्यति तो एवं अत्र वर्णग्रहणं नकारलोपः आदेशः प्राप्ति अथ संघातग्रहणम् अन्त्यस्य लोपः कस्मात् न भवति सिद्धः अन्त्यलोपः यस्येति च इत्येव तत्र आरम्भसामर्थ्यात् सर्वस्यैव लोपः भविष्यति एवं अत्र उच्यते अत्र लोपकृते आदेशः न प्राप्नोति अथ संघातग्रहणं करणीयं संघातग्रहणे अन्तस्य लोपः कस्मात् न भवति सिद्धो एवं अन्त्यलोपः यस्येति च सूत्रेण अन्त्यलोपः भवति किन्तु आरम्भसामर्थ्यात् तत्र आरम्भसामर्थ्यात् सर्वस्य भविष्यति सर्वस्य तत्र कार्यं भविष्यति तात्पर्यम् एवम् एतत् सूत्रस्य व्याख्यानं भगवता भाष्यकारेण कृतम् अग्रे तावत् सूत्रं वर्तते हायनान्त युवादिभ्यो अण् हायनान्त युवादिभ्यो अण् इति सूत्रविषये अत्र काशिकाकारः वदति यत् हायनान्तेभ्यः प्रातिपदिकेभ्यः युवादिगणपठितेभ्यश्च अण् प्रत्ययः भवति भावकर्मणोः अर्थयोः तो द्विहायनस्य भावः कर्म द्वैहायनं त्रिहायनस्य भावः कर्म त्रैहायनम् इति रूपद्वयं हायनान्तस्य शब्दस्य अत्र दर्शितम् अग्रे तावत् युवादिगणपठितानाम् अत्र वर्तते यथा युवादिगणपठिते तत्र युवन शब्दः स्थविर शब्दः अत्र यूनः भावः कर्म वा स्थविरस्य भावः कर्म वा इति विग्रहे अत्रापि अणप्रत्ययादि प्रत्यये तत्र विषये अत्र कथनं भवति तेन अत्र अणप्रत्यये कृते सति यौवनं स्थाविरम् इति प्रयोगः अत्र इति प्रयोगो सिद्ध्यतः श्रोत्रियस्य यलोपश्च वाच्यः श्रोत्रियस्य भावः कर्म वा अत्र श्रोत्रिय शब्दात् अत्रापि अणप्रत्ययः यकारस्य संघातस्य लोपः भवति तेन श्रौत्रम् इति रूपं जायते एवं रूपेण तथा विधानम् एतस्य दर्शितम् अग्रे तावत् युवादिगणे येषां पाठः वर्तते ते शब्दाः वर्तन्ते युवन स्थविर होत्री यजमान कमण्डलु पुरुषासे सुहृत् यात्री श्रवण कुस्त्री सुस्त्री सुहृदय सुभ्रातृ वृषल दुर्भ्रातृ हृदयासे
क्षेत्रज्ञ कृतक परिव्राजक कुशल चपल निपुण पिशुन सब ब्रह्मचारिन कुतूहल अनुशंस एते युवादिगण पठिताः शब्दाः सन्ति। एतेभ्यः अत्र अणप्रत्ययस्य विधानं भवति। भाष्यकारः अत्र कथयति अणप्रकरणे श्रोत्रियस्य यलोपश्च इति वार्तिकमत्र पठति। अर्थात् अणप्रकरणे श्रोत्रियशब्दादपि अणप्रत्ययः भवति। श्रोत्रियशब्दस्य यकारस्य संघातस्य लोपो भवति। अणप्रकरणे श्रोत्रियस्य उपसंख्यानं कर्तव्यं। घ लोपश्च वक्तव्यः। अत्र घकारस्य लोपः भवति। अर्थात् घ प्रत्ययस्य तेन यतोहि श्रौत्रं हरति इति श्रोत्रियः। एवम् अत्र श्रोत्रियस्य भावः श्रौत्रम् इति भवति। तेन अत्र श्रुतकार्यस्य कृते तो एवम् अत्र विचारः सञ्जातः। एतस्य भाष्यस्थ पंचमाध्यायस्य प्रथमपादस्य पूर्णता अपि जायते। अत्र घलोपस्य इति विषये अत्र कैयटः कथयति यथा छान्दसः श्रोत्रभावः घंश्च प्रत्यय इति पक्षः तदा घस्य लोपः यददु वाक्यार्थे पदवचनम् इति दर्शनं तदा घ शब्देन इय इति रूपं लक्ष्यते क्वचित् यलोपस्य इत्यपि पाठः वर्तते। एवं कैयटः एतस्य विषये किमपि तत्र एतत् प्रतिपादितवान्। अत्र उद्योतकारः तत्र च य इति संघात ग्रहणं पश्चात् इकारस्य यस्येति च लोपः। अर्थात् अत्र इय इत्यत्र यकार संघातस्य अत्र लोपः भवति यलोपस्य इत्यनेन इय घटकस्य इकारस्य त यस्येति च इत्यनेन लोपः भवति। तेन श्रोत्री इत्यस्य श्रौत्रम् इति रूपं निष्पद्यते। तो इत्थम् एतस्य पंचमाध्यायस्य प्रथमपादस्य पूर्णता जायते। अत्रैव विरम्यते च। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।